अथ एकषष्टितमः सर्गः। शुनः शेपः विक्रयः। विश्वामित्रो महात्माथा प्रस्थितान् प्रेक्षवतान् ऋषीन् अब्रवीन्नरशार्दूला सर्वांस्तान् वनवासिनः। महान् विघ्नः प्रवृत्तोऽयं दक्षिणामास्थितो दिशमन्यां प्रपत्स्यामं तत्र ताप्स्यामः महेतपः। पश्चिमायां विशालायां पुष्करेषु महात्मनः सुखं तपश्चरिष्यामो वरं तद्धि तपोवनम्। एवमुक्त्वा महातेजाः पुष्करेषु महामुनिः तप उग्रं दुराधर्षं तेपे मूलफलाशनम्। एतस्मिन्नेव काले तु अयोध्याधिपतिर्नृपः अम्बरीषा इति ख्यातो यष्टुं समुपचक्रमे। तस्य वै यजमानस्य पशुमिन्द्रो जहरः। प्रणष्टे तु पशो विप्रो राजानामिदमब्रवीत् पशुरद्याहृतो राजन् प्रणष्टस्तव दुर्नयात्। अरक्षितारं राजानं घ्नन्ति दोषा नरेश्वर प्रायश्चित्तं महद्वै तन्नरं वा पुरुषशभा। आनयस्व पशुं शीघ्रं यावत् कर्म प्रवर्तते। उपाध्यायावचः श्रुत्वा स राजा पुरुषशभा अन्वियेषा महाबुद्धिः पशुं गोभिः सहस्रशः। देशान् जनपदांस्तान् नगराणि वनानि च आश्रमाणि च पुण्यानि मार्गमाणो महीपतिः। सपुत्रसहितं ताता सभार्यं रघुनन्दन भृगुतुङ्गे समासीनां रुचिकं सन्ददर्शः। तमुवाच महातेजाः प्रणम्याभिप्रसाद्य च ब्रह्मर्षिं तपसा दीप्तं राजर्षिरमितमप्रभः। पृष्ट्वा सर्वत्र कुशलां रुचिकं तमिदं वचः। गवां शतसहस्रेण विक्रीणीषे सुतं यदि पशोरर्थे महाभागा कृतकृत्योऽस्मि भार्गव। सर्वे परिगता देशा यज्ञियं न लभेषु पशुं दातुमर्हसि माल्येन सुतमेकमितो मम। एवमुक्तो महातेजा रुचिकस्त्वब्रवीद्वचः नाहं ज्येष्ठं नरश्रेष्ठा विक्रियाणीयां कथञ्चन। रुचिकस्यावचः श्रुत्वा तेषां माता महात्मना उवाच नरशार्दूलामम्बरीषं तपस्विनी अविक्रेयं सुतं ज्येष्ठं भगवानाह भार्गवः। ममापि दयितं विद्धि कनिष्ठं शुनकं नृप तस्मात् कनीयसं पुत्रं न दास्ये तव पार्थिव। प्रायेण हि नरश्रेष्ठा ज्येष्ठा पितृषु वल्लभाः मातॄणां च कनीयांसां तस्माद्रक्षे कनीयसम्। उक्तवाक्ये मुनौ तस्मिन् मुनिपत्न्यां तथैव च शुनः शेपः स्वयं रामा मध्यमो वाक्यमब्रवीत्। पिता ज्येष्ठमविक्रेयं माता चाह कनीयसं विक्रीतं मध्यमं मन्ये राजन्पुत्रं नमस्व माम्। अथ राजा महान् रामा वाक्यान्ते ब्रह्मवादिनः हिरण्यस्य सुवर्णस्य कोटिभिरत्नराशिभिः गवां शतसहस्रेण शुनः शेपं नरेश्वरः। गृहीत्वा परमप्रीतो जगाम रघुनन्दन अम्बरीषस्तु राजर्षि रथमारोप्य सत्वरः। शुनः शेपं महातेजा जगामाशु महायशः। ओम तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रकाण्ड संहितायां बालकाण्डे शुनः शेपः विक्रयो नाम एकषष्टितमः सर्गः। द्विषष्टितमः सर्गः। अम्बरीषयज्ञः। शुनः शेपं नरश्रेष्ठा गृहीत्वा तु महायशाः यश्राम्यत् पुष्करे राजा मध्याह्ने रघुनन्दन। तस्य विश्रममाणस्य शुनः शेपो महायशाः पुष्करक्षेत्रमागम्य विश्वामित्रं ददर्शः। तप्यन्तां ऋषिभिः सार्धं मातुलं परमातुरः विवर्णवदनो दीनस्तृष्णया चाश्रमेण च। पपान्ताङ्के मुनेराशो वाक्यं चेदमुवाचः। न मेऽस्ति माता न पिता ज्ञातयो बान्धवः कुतः त्रातुमर्हसि मां सौम्या धर्मेण मुनिपुङ्गव।
त्राता त्वं हि मुनिश्रेष्ठा सर्वेषां त्वं हि भावनः राजा चाकृतकार्याय सत्या स्यादहं दीर्घायुरव्ययः स्वर्गलोकामुपाश्नीयां तपस्त्वप्याह्यनुत्तमं त्वं मे नाथो ह्यनाथस्य भवा भव्येन चेतसा पितेव पुत्रं धर्मात्मं श्रातुमर्हसि किल्बिषात् तस्य तद्वचनं श्रुत्वा विश्वामित्रो महातपाः सान्तयित्वा बहुविधं पुत्रानिदमुवाचः यत्कृते पितरः पुत्रान् जनयन्ति शुभार्थिनः परलोकहितार्थाय तस्य कालो यमागतः अयं मुनिसुतो बालो मत्तः शरणमिच्छति अस्य जीवितमात्रेण प्रियं कुरुत पुत्रकाः सर्वे सुकृतकर्माणः सर्वे धर्मपरायणाः पशुभूतानरेन्द्रस्य तृप्तिमग्निः प्रयच्छत नाथवांशाशुनश्चेपो यज्ञश्चाग्निविघ्नितो भवेत् तर्पिताश्च स्युर्मम चापि कृतं वचः मुनेस्तु वचनं श्रुत्वा मधुष्यन्दादयसुताः न साभिमानं नरश्रेष्ठा सलीलामिदमब्रुवन् कथमात्मा सुतान् हित्वा त्रायसेन्यासुतं विभो अकार्यामिव पश्यामः श्वमांसमिव भोजने तेषां तद्वचनं श्रुत्वा पुत्राणां मुनिपुङ्गवः क्रोधसंरक्तनयनो व्याहर्तुमुपचक्रमे निस्साध्वासमिदं प्रोक्तं धर्मादपि विगर्हितम् अतिक्रम्य तु मद्वाक्यं दारुणं रोमहर्षणं श्वमां सम्भोजिनः सर्वे वासिष्ठा इव चातिषु पूर्णं वर्षसहस्रं तु पृथिव्यामनुवत्स्यथ कृत्वा शापसमायुक्तान् पुत्रान् मुनिवरस्तदा शुनश्चेपमुवाचार्थं कृत्वा रक्षां निरामयं पवित्रपाशैरासक्तो रक्तमाल्यानुलेपनः वैष्णवं यूपमासाद्या वाग्भिरग्नमुदाहर इमे तु गाथे द्वे दिव्ये गायेथा मुनिपुत्रक अम्बरीषस्य यज्ञेऽस्मिंस्ततः सिद्धिमवाप्स्यसि शुनश्चेपो गृहीत्वा तु ते गाथेषु समाहितः त्वरया राजसिंहं तम् अम्बरीषमुवाचः राजसिंहं महासत्त्वा शीघ्रं गच्छावहे सतः निर्वर्तयस्व राजेन्द्रा दीक्षां च समुपाविश तद्वाक्यां ऋषिपुत्रस्य श्रुत्वा हर्षसमुत्सकः जगामा नृपतेः शीघ्रं यज्ञवाटमतन्द्रितः सदस्यानुमते राजा पवित्रकृतलक्षणं पशुं रक्ताम्बरं कृत्वा यूपेतं समबन्धयत् सबद्धो वाग्भिरगृह्याभिरभितुष्टावैसुरौ इन्द्रमिन्द्रानुजं चैव यथावन्मुनिपुत्रकः ततः प्रीतः सहस्राक्षो रहस्यास्तुतितर्पितः दीर्घमायोस्तथा प्रादच्छनश्चेपाय राघव स च राजा नरश्रेष्ठा यज्ञस्यान्तामवाप्तवान् फलं बहुगुणं रामा सहस्राक्षप्रसादजं विश्वामित्रोऽपि धर्मात्मा भूयस्तेऽपि महातपाः पुष्करेषु नरश्रेष्ठा दशवर्षशतानि च तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे अम्बरीषयज्ञो नाम द्विषष्टितमः सर्गः अथ त्रिषष्टितमः सर्गः मेनकानिर्वासः पूर्णे वर्षसहस्रे तु व्रतस्नातं महामुनिम् अभ्यागच्छन् सुराः सर्वे तपः फलचिकीर्षवः अब्रवीत् सुमहातेजा ब्रह्मासुरचिरं वचः ऋषिस्त्वामसि भद्रन्ते स्वार्जितैः कर्मभिः शुभैः तमेव मुक्त्वा देवेशास्त्रिदिवं पुनरभ्यगात् विश्वामित्रो महातेजा भूयस्तेऽपि महत्तपः ततः कालेन महता मेनका परमप्सराः पुष्करेषु नरश्रेष्ठा स्नातुं समुपचक्रमे तां दर्दर्श महातेजा मेनकां कुशिकात्मजः रूपेण प्रतिमां तत्र विद्युतं जलधे यथा दृष्ट्वा
वशगो मुनिस्तामिदमब्रवीत् अप्सरः स्वगतं तेस्तोद्वसा चेह ममाश्रमे अनुगृह्णीष्व भद्रन्ते मदनेन सुमोहितम् इत्युक्ता वरारोहाः तत्रावासमथाकरोत् तस्यां वसन्त्यां वर्षाणि पञ्च च राघव विश्वामित्राश्रमे तस्मिन् सुखेनाव्यतिचक्रमुः अथ काले गते तस्मिन् विश्वामित्रो महामुनिः सव्रीडा इव संवृत्तश्चिन्ताशोकपरायणः बुद्धिर्मुने समुत्पन्ना सामर्षा रघुनन्दन सर्वं सुराणां कर्मेतत् तपोपहरणं महत् अहोरात्रापदेशेन गताः संवत्सरा दश काममोहाभिभूतस्य विघ्नोऽयं प्रत्युपस्थितः विनिश्वसन्मुनिवरः पश्चात्तापेन दुःखितः भीतामप्सरसं दृष्ट्वा वेपतिं प्राञ्जलिं स्थितं मेनकां मधुरैर्वाक्यैः विसृज्य कुशिकात्मजः उत्तरं पर्वतं रामा विश्वामित्रो जगामः सकृत्वा नेष्ठिकीं बुद्धिं तप्तो कामो महातपाः कौशिकी तीरमासाद्य तपस्तेपे सुदारुणं तस्य वर्षसहस्राणि घोरं तप उपासतः उत्तरे पर्वते रामा देवतानमभूद्भवयम् आमन्त्रयन् समागम्य सर्वे सर्षिगणासुराः महर्षिशब्दं लभतां साद्वयं कुशिकात्मजः देवतानां वचः श्रुत्वा सर्वलोकपितामहः अब्रवीन्मधुरं वाक्यं विश्वामित्रं तपोधनं महर्षे स्वागतं वत्सा तपसोग्रेण तोषितः महत्त्वं ऋषिमुख्यत्वं ददामि तव सुव्रत ब्रह्मणः सा वचः श्रुत्वा सर्वलोकेश्वरस्य न विष्णो न सन्तुष्टो विश्वामित्रस्तपोधनः प्राञ्जलिः प्रणतो भूत्वा सर्वलोकपितामहं प्रत्युवाचा ततो वाचं विश्वामित्रो महामुनिः ब्रह्मर्षि शब्दमतुलं स्वार्जितैः कर्मभिः शुभैः यदि मे भगवानाः ततोऽहं विजितेन्द्रियः तमुवाचा ततो ब्रह्मा न तावत् त्वं विजितेन्द्रियः यतः स्वामुनिशार्दूला इत्युक्त्वा त्रिदिवं गतः विप्रस्थितेषु देवेषु विश्वामित्रो महामुनिः ऊर्ध्वबाहुर्निरालम्बो वायुभक्षस्तपश्चरन् घर्मे पञ्चतपा भूत्वा वर्षास्वाकाशसंश्रयः शिशिरे सलिलस्थायी रात्र्याः नीतपोधनः एवं वर्षसहस्रं हि तपो घोरमुपागमत् तस्मिन् सन्तप्यमाने तु विश्वामित्रे महामुनौ सम्भ्रमः समहानासीत् सुराणां वसवास्य च रम्भामप्सरसं शक्रः सह सर्वैर्मरुद्गणैः उवाचात्मा हितं वाक्यं हितं कौशिकमस्य च तत्सत् इत्यार्षे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे मेनकानिर्वासो नाम 63तमः सर्गः अथ 64तमः सर्गः रम्भाशापः सुरकार्यमिदं रम्भे कर्तव्यं सुमहत्वया लोभनं कौशिकस्येह काममोहसमन्वितं तथोक्ता साप्सरा रामा सहस्राक्षेण धीमता व्रीडिता प्राञ्जलिर्भूत्वा प्रत्युवाचा सुरेश्वरम् अयं सुरपते घोरो विश्वामित्रो महामुनिः क्रोधमुत्सृक्षते घोरं मयि देव न संशयः ततो हि मे भयं देव प्रसादं कर्तुमर्हसि एवमुक्तस्तया रामारम्भया भीतया तया तामुवाचा सहस्राक्षो वेपमानां कृताञ्जलिं मा भैषीरम्भे भद्रन्ते कुरुष्व मम शासनं कोकिलो हृदयग्राहे माधवे रुचिरद्रुमे अहं कन्दर्पसहितः स्थास्यामि तव पार्श्वतः त्वं हि रूपं बहुगुणं कृत्वा परमभास्वरं तं ऋषिं कौशिकं भद्रे भेदयस्व तपस्विनं सा श्रुत्वा वचनं तस्या कृत्वा रूपमनुत्तमं लोभयामास ललिता विश्वामित्रं शुचिस्मिता कोकिलस्य स शुश्रावा वल्गुव्याहरतस्वनं
सम्प्रहृष्टेन मनसा तथा येनामुदैक्षत अथा तस्य च शब्देन गीतेन प्रतिमेन च दर्शनेन च राम्भाया मुनिः सन्देहमागतः सहस्राक्षस्य तत्कर्म विज्ञाय मुनिपुङ्गवः रम्भां क्रोधसमाविष्टः शशापाकुशिकात्मजः यन्मां लोभायसे रम्भे कामक्रोधजयेशिनं दशवर्षसहस्राणि शैली स्थास्यसि दुर्भगे ब्राह्मणः सुमहातेजस्तपोबलसमन्वितः उद्धरिष्यति रम्भे त्वां मत्क्रोधा कलुषीकृता एवमुक्त्वा महातेजा विश्वामित्रो महामुनिः अशक्नुवन् धारयितुं क्रोधं सन्तापमागतः तस्य शापेन महता रम्भाशैली तथाभवत् वचः श्रुत्वा च कन्दर्पो महर्षे सा च निर्गतः कोपेन स महातेजास्तपोपहरणे कृते इन्द्रियैरजितैरामानलेभे शान्तिमात्मनः बभूवास्यामनश्चिन्ता तपोपहरणे कृते नैव क्रोधं गमिष्यामि न च वक्ष्ये कथञ्चन अथवा नोच्छ्वसिष्यामि संवत्सरशतान्यपि अहं विशोषयिष्यामि हयात्मानं विजितेन्द्रियः तवाद्यावद्धि मे प्राप्तं ब्राह्मण्यं तपसार्जितम् अनोच्छ्वसन्न भुञ्जानां स्तिष्ठेयं शाश्वती समाः न हि मे तप्यमानस्याक्षयं यास्यन्ति मूर्तयः एवं वर्षसहस्रस्य दीक्षां सा मुनिपुङ्गवः चकारा प्रतिमां लोके प्रतिज्ञां रघुनन्दन इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे रम्भाशापो नाम 64तमः सर्गः।